व्यास उवाच ब्रह्मलोकादूत्वभागे सर्वलोकोऽस्ति यः श्रुतः मणिद्वीपः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकोस्ततः स्मृतः पुरा पराम्बयैवायम् कल्पितो मनसेच्छया सर्वादौ निजवासार्थम् प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वास्मात् सर्वलोकोऽधिकः स्मृतः नैतत्समम् त्रिलोक्याम् तु सुन्दरम् विद्यते क्वचित् छत्रीभूतम् त्रिजगतो भवसन्तापनाशकम् छायाभूतम् तदेवास्ति ब्रह्माण्डानाम् तु सप्तम बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्गस्तनोत्कीर्णतरङ्गशतसङ्कुलः रत्नाच्चवालुकायुक्तो जशशङ्खसमाकुलः वीचिसङ्घर्षसञ्जातलहरीकरणशीतलः नानाध्वजसमायुक्ता नानापोतगतागतैः विराजमानः परितस्तीररत्नद्रुमो महान् तदुत्तरमयो धातु निर्मितो गगने ततः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरण नानायुद्धविशारदाः रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थम् समायान्ति ये देवा जगदीशितुः तेषाम् गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयहेषाखुराघातभदिरीकृतधिम्मुखः गणैः किल किलारावैर्वेत्रहस्तैश्च ताडिताः सेवका देवसङ्घानाम् भ्राजन्ते तत्र भूमिप तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित् कस्यचिच्छ्रूयतेऽत्यन्तम् नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरम् महासारधातु निर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्चिरः तेजसा स्याच्च तगुणः पूर्वसालादयम् परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातियः सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरम् पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरवसङ्कुलाः पनसावकुलालोद्रा कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गा कट्पलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जगनेपलाः तालास्तमालासालाश्च कङ्कोला नागभद्रकाः पुन्नागापीलवः साल्वकावैकर्पूरशाकिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तदा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूधिकास्तालपर्णैश्चैव तदेक्षवः क्षीरवृक्षाश्च कदिराश्चिञ्चाधल्लातकास्तथा रुचथा कुटजा वृक्षा बिल्ववृक्षास्तदैव च तुलसीनाम् वनान्येवम् मल्लिकानाम् तदैव च इत्यादितरुजातीनाम् वनान्युपवनानि च नानावापीशतैर्युक्तान्येवम् सन्ति धराधिपा कोकिलारावसंयुक्ता गुञ्जभ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धश्चायास्तरोत्तमाः नाना ऋतुभवा वृक्षा नाना पक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतः सुखव्रातसारिका पक्षमारुतैः
हंसपक्षः समुद्भूतव्रातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवनपूरितम् तद्वनोत्तमम् सहितम् हरिणीयूदैर्धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारावैशुकप्रदैः नादितम् तद्वनम् दिव्यम् मधुस्राविसमन्ततः कांस्यशालादुत्तरे तु ताम्रशालः प्रकीर्तितः चतुरस्रः समाकारमुन्नत्या 7 योजनः द्वयोस्तु शालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका एषाम् तरूणाम् पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च 10 योजनगन्धो हि बृहस्पति समन्ततः तद्वनम् रक्षितम् राजन् वसन्तेन तु नानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्र विराजितः पुष्पभूषाभूषितश्च पुष्पासवविघार्नितः मधुश्रीर्माधवश्रीश्च 2 भार्ये तस्य सम्मते क्रीडतस्मेदवदने समस्तबककन्दुकैः अतीव रम्यम् विपिनम् मधुस्राविसमन्ततः 10 योजनपर्यन्तम् कुसुमामोदवायुना पूरितम् दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितम् तद्वनम् दिव्यम् मत्तकोकिलनादितम् वसन्तलक्ष्मी संयुक्तम् कामिकामप्रवर्धनम् ताम्रशालादुत्तरत्र शीशशालः प्रकीर्तितः समुच्चाय स्मृतोऽप्यस्य 7 योजनसङ्ख्यया सन्तानवाटिका मध्ये शालयोस्तु 2 10 योजनगन्धस्तु प्रसूनानाम् समन्ततः हिरण्याभानि कुसुमान्युत्पल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नामकस्तस्या वाटिकाया नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च 2 भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनाम् वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारः शोभितो राजन् शीतलाम्बुनिषेविभिः शीशशालादुत्तरत्राप्यारकूटमयः शुभः प्राकारो वर्तते राजन् मुनियोजनधैर्यवान् हरिचन्दनवृक्षाणाम् वाटी मध्ये तयो स्मृता शालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचः स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीश्चन्नभस्य श्रीस्वरस्यारस्य मालिनी अम्बादुलानि रत्नैश्च भ्रामन्ते मेघयन्तिका वर्षयन्ते च पुनिका वारिधारा च सम्मताः वर्षस्थो 12 प्रोक्ता शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्भूनि रागचित्तसमानि च वसन्ति देवासिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थम् समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे 7 योजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठाता सम्प्रोक्ता शरदृतुरनामयः विशुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गना सपरिच्छदाः पञ्चलोहमयादग्रे 7 योजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यशालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता 10 योजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वाण्ये देवी कर्मकारिणः तत्रादिनादः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः
स्वगुणः सायुधः सर्वान् रागिणो रञ्जयन् नृप सहस्री च सहस्य श्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णः सालसम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधारा प्रवर्तन्ते सहस्रशः याभिर्निप्येतपेताभिर्निजानन्दोऽनुभूयते तत्रादिनादः सम्प्रोक्तशैशिरर्तुर्महोदयः तपस्वी च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्याम् वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्ना महानन्दसमन्विताः साङ्गना परिवार्यैस्तु सङ्गसः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालकुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालबालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूपक्षिणश्चैव रत्नवर्णजलानि च मण्डपा मण्डपस्तम्बा सरांसि कमलानि च प्राकारे तत्र यद्यस्यात् तत्सर्वम् तत्समम् भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृप दिक्पाला निवसन्त्यत्र प्रतिब्रह्माण्डवर्तिनाम् दिक्पालानाम् समुष्ट्यात्मा रूपा स्फूर्जज्वरायुधाः पूर्वाशायाम् समुत्तुङ्गशृङ्गा पूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात् ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेना परिवृतो राजते तस्य तक्रतुः देवाङ्गना गणयुता सची तत्र विराजते वह्निकोणे वह्निपुरे वह्निपो सदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां याशायां यमपुरी तत्र दण्डधरो महान् स्ववठैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो वास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसै परिवारितः खड्गधारे स्फुरन्नास्ते निवृत्तिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महायशसमारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्रादितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैर्परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षादिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोदननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्दरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनघ्यरत्नखचितो यत्र रुद्रोदिदैवतम् मन्युमां दीप्तनयनो बद्धपृष्ठमहेशुदिः स्फूर्जद्धनुर्वामहस्तो दिज्जद्धन्वभिरावृतः स्वसमानैरसङ्ख्यातरुद्रैर्शूलवरायुधैः विकृतास्यैकराळास्यैर्वमद्वह्निभिरावृतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचराये च ये च भूमिचरा स्मृताः रुद्राद्याये स्मृता रुद्रास्त्यै सर्वैश्च समावृतः रुद्राणी कोटिसहितो भद्रकाళ్यादिमातृभिः
नानाशक्तिसमाविष्टधामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डमालाधरो नागबलयो नागकन्धरः व्याघ्रचर्मपरीदानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदादिगणावृतः निनदड्डमरुद्वानैर्बधिरीकृतदिन्मुखः अट्टहासास्फोटशब्दैः संश्रासितनवस्तलः भूतसङ्गसमाविष्टो भूताभासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्शतशो नृप मध्ये भुवि समासीनाश्चतुष्षष्टिमिता कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्य स्थिता सदा स्वस्वलोकजनैर्जुष्टा स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणु त्वं जय मे जय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधा भिक्ष्या माया संज्ञा वसुन्धरा त्रिलोकदात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला च मला तत्त्वदरुणी पुनरारुणी प्रकृतिर्विकृतिर्सृष्टिस्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यान्या सुरासुरविमर्दिनी लम्बोष्टी चाध्वकेशी च बहुशीर्षा वृकोदरी प्रधरेकाह्वया पश्चाश्च शिरेका तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमदना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चाद् विश्वरूपासुरादिका क्षयङ्करी भवेश्चक्तिर्रक्षोभ्या च ततः परम् सत्यवादिन्यत प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः ज्वलज्जिह्वानना सर्वा वमन्त्यो वह्निमुल्बणम् जलम् पिबामः सकलम् संहरामो विभावसुम् पवनम् स्तम्भयामो व्यभक्षयामोऽखिलम् जगत् इति वाचम् सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधरा सर्वा युद्धायैर्वोत्सुका सदा दंष्ट्राकटकटारावैर्बधिरीकृतदिन्मुखाः पिङ्गोर्ध्वकेस्य सम्प्रोक्ताश्चापबाणकरा सदा शताक्षौहिणिका सेनाप्याकैकस्या प्रकीर्तिता एकैकसिक्तेः सामर्थ्यम् लक्षब्रह्माण्डनाशने शताक्षौहिणिका सेना तादृशीमुपसप्तमा किम् न कुर्यात् जगत्यस्मिन् न शक्यम् वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् सारे स्थिता मुने रथानाम् गणना नास्ति हयानाम् करिणाम् तथा शस्त्राणाम् गणना तद्वद्गणानाम् गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनदैर्घ्येन प्राकारो वर्तते महान् बाष्वज्जपा प्रसूनावो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च पक्षिणस्तम्भपर्याश्च वृक्षा वाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहः तन्मध्यस्था महादेव्यो द्वात्रिंशच्चक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदसाले सन्नद्धा पिशाचवदना नृप स्वर्लोकवासिभिर्नित्यम् पूजिताश्चक्रबाहवः क्रोधरक्षेक्षणाभिन्दि पचच्चिन्दिदहेति च वदन्ति सततम् वाचम् युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्तेर्दशाक्षौहिणिका मता
सेना तत्राप्येकशक्तिर्लक्ष ब्रह्माण्डनाशनी तादृशीनाम् महासेना वर्णनीया कथम् नृपा रथानाम् नैव गणानाम् वाहनानाम् तदैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासाम् नामानि वक्ष्यामि पापनाशकराणि च विद्या ह्रीपुष्टयः प्रज्ञा सिनी वाली कुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणी रुद्धिधा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी निशुम्भ शुम्भ मधिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणी शङ्करार्धशरीरिणी नारी नारायणी चैवातिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यद्येता कुपिता देव्यस्तदा ब्रह्माण्डनाशनम् पराजयो न चैतासाम् कदाचित् क्वचिदस्ति हि गोमेदकमयादग्रे सद्वज्रमणि निर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटः शृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सारस्तन्मध्य भूम्यादि सर्वम् हीरमयम् स्मृतम् गृहाणि वीथयोरत्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशा दीर्घिका श्रेणयो वाप्यस्तडागा कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्तकरा काश्चिच्चषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तच्छत्रधारिण्यश्चामराणाम् विदारिकाः नानावस्त्रधरा काश्चित् पुष्पकराम्बुजाः नानादर्शकरा काश्चित् कुङ्कुमलेपनम् धारयन्त्यः कज्जलम् च सिन्दूरचषकम् परा काचिच्चित्रक निर्मात्य पादसंवाहने रताः काचित् भूषाकारिण्यो नानाभूषाकरापराः पुष्पभूषण निर्मात्य पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्व्य एवं विधा पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले सवशात् तुच्छीकृतजगत्त्रयाः एतादूत्य स्मृता देव्य शृङ्गारमदगर्विताः तासाम् नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवन वेगा स्यात् तदा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्गाम समानान्यक्वणत् काञ्ची गुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशला सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तदैतासाम् प्राकाराद् बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैढूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैढूर्यभूमि सर्वापि गृहाणि विविधानि च वीथ्योरध्या महामार्गा सर्वे वैढूर्यनिर्मिताः वापी कूपतडागाश्च स्रवन्तीनाम् तटानि च वालुका चैव सर्वापि वैढूर्यमयि निर्मिता तत्राष्टदिक्षु परितो ब्रह्म्यादीनाम् च मण्डलम् निजैर्गणैर्परिवृतम् राजते नृपसत्तमा प्रतिब्रह्माण्डमातॄणाम् ताः समष्टयैरिताः ब्राह्मी महेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तदेन्द्राणी चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मा रुद्रादिदेवानाम् समाकारास्तु ता स्मृताः जगत्कल्याणकारिण्य स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वाषु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः नन्तिनः कोटिशो वाहा
तैर्युक्तास्यन्दनास्तद्वत्कोटिशो नृपनन्दन पार्ष्णिग्राह समायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैधूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलास्म निर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मम् तु सम्प्रोक्तम् बहुयोजन विस्तृतम् षोडशारम् दीप्यमानम् सुदर्शनमिव परम् तत्र षोडश शक्तीनाम् स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासाम् नामानि वक्ष्यामि शृणु मे नृपसप्तमा कराळी विकराळी च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मी श्रुतिश्चैव स्मृतिधृतिः श्रद्धा मेधामतिः कान्तिरार्या षोडश शक्तयः नीलजीमूत सङ्काशा करबालकराम्बुजाः समाकेटकधारिण्यो युद्धो प्राकान्तमानसाः सेनान्यः सकला एता श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्ड संस्थानाम् शक्तीनाम् नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथ समारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमम् वक्तुम् सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहु विस्तृतः मुक्ता प्राकारबुदिदो दशयोजनदैर्घ्यवान् मध्यभू पूर्ववक्त्रोक्ता तन्मध्येष्टदलाम्बुजम् मुक्ता मणिगणाकीर्णम् विस्तृतम् तु सकेसरम् तत्र देवी समाकारा देव्यायुधधरा सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशला सर्वकार्येषु स्वामि कार्यपरायणाः देव्यभिप्राय बोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ता प्रतिब्रह्माण्डवर्तिनाम् प्राणिनाम् ता समाचारम् ज्ञानशक्त्या विदन्ति च तासाम् नामानि वक्ष्यामि मत्तः शृणुकोत्तमा अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवरा भीतिधरा अरुणविग्रहः विश्वसम्बन्धिनीम् वार्ताम् बोधयन्ति प्रतिक्षणम् मुक्ता सालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तदैव च षट्कोणमत्र विस्तीर्णम् कोणस्ता देवता शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगणाभीतिदण्डायुधधरः परः तथायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्तिः ये ब्रह्म विग्रहः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनाम् विग्रहाश्च ते नित्यम् तत्र सन्तिः रक्षः कोणे शङ्खचक्र गदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहः सन्ति मध्यकूर्माधयो किलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्तिः वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्तते तः सरस्वत्यपि तादृशी ये ये तु रुद्रभेदास्युर्दक्षिणास्यादयो नृप गौरी वेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्त्रश्च तत्रैव निवसन्ति अग्निकोणे रत्नकुम्भम् तदा मणिकरण्डकम् दधानो निजहस्ताभ्याम् कुबेरोदननायकः नानावीधी समायुक्तो महालक्ष्मी समन्वितः
देव्यानिधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरति संयुतः पाशाङ्कुशधनुर्बाणधरो नित्यम् विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिता सदा ईशानकोणे विघ्नेशो नित्यम् पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य याया सन्ति नृपोत्तमा ताः सर्वा निवसन्त्यत्र महैश्वर्यसमन्विताः प्रतिब्रह्माण्ड संस्थानाम् ब्रह्मादीनाम् समष्टयः एते ब्रह्मादयः प्रोक्ता सेवन्ते जगदीश्वरम् महामारक तस्याग्रे शतयोजनदैर्घ्यवान् प्रवासालोऽस्य परः कुङ्कुमारुण विग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानाम् स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगना रक्ता चतुर्दे तु कराळिका महोच्चुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालदग्रे तु नवरत्नविनिर्मितः बहुयोजन विस्तीर्णो महासालोऽस्ति भूमिप तत्र चाम्नाय देवीनाम् सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिप निजा वरुणदेवीभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवता सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहम् महत् तत्रत्यम् वस्तु मात्रम् तु चिन्तामणिविनिर्मितम् सूर्योद्गारोपलैस्तद्वत् चन्द्रोद्गारोपलैस्तदा विद्युत्प्रभोपलैस्तम्भा कल्पितास्तु सहस्रशः येषाम् प्रभाभिरन्तस्तम् वस्तु किञ्चिन्न दृश्यते व्यास उवाच तदेव देवी सदनम् मध्यभागे विराजते सहस्रस्तम्भ संयुक्ता चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितान संयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाकान्त्या भ्राजन्ते मण्डपाशुभाः तन्मण्डपानाम् परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलका स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्स्रवा नृपा महापद्माटवी तद्वद्रत्नसोपान निर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुरता हंसकारुण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानाम् सुगन्धैस्तु मणिद्वीपम् सुवासितम् शृङ्गारमण्डपे देव्यो गायन्ति विविधैश्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशम् शिवा ज्ञानोपदेशम् कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षा विचिन्तनम् मन्त्रिणी सहिता नित्यम् करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैपरैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्म विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चपुरा प्रोक्ता फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थम् द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायम् तदर्धाङ्गो महेश्वरः कन्दर्पदर्शनासोद्यत् कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीति परशून् वरम् च निजबाहुभिः ददानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशः चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रः शीतलद्युतिः वामाङ्के सन्निषण्णास्या देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णा काञ्चीधाम विराजिता तप्त काञ्चन सन्नद्ध वैधूर्याङ्गदभूषणा
కనశ్రీ చక్రతాటంక విటంక వదనాంబుజ లలాటకాంతి విభవ విజితార్థ సుధాకర బింబకాంతి తిరస్కారీ రథచ్చద విరాజిత లసత్ కుంకుమ కస్తూరి తిలకోద్భాసితానన దివ్య చూడామణి స్పారచ్చం చంద్రక సూర్యక ఉద్యత్యవి సమస్వచ్చ నాసాభరణ బాసురా చింతాకలంబిత స్వచ్ఛ ముక్త గుచ్చ విరాజిత పాటీర పంక కర్పూర కుంకుమాలంకృతస్తని విచిత్ర వివిధ కల్ప కంబు సంకాశ కంధర దాడిమీ ఫల బీజాభ దంత పంక్తి విరాజిత అనఘ్యరత్న ఘటిత ముకుటాంచిత మస్తక మత్తాలిమాల విలసద్లకాడ్యముఖాంభుజ కలంకకార్ష నిర్ముక్త శరశ్చంద్ర నిభానన జాహ్నవీ సలిలావర్త శోభినా విభూషిత మాణిక్య శకలాభద్ర ముద్రికాంగుళి భూషిత పుండరీకదళాకార నయనత్రయ సుందరీ కల్పితాశ్చ మహారాగ పద్మరాగోజ్వల ప్రభా రత్నకింకిణికాయుక్త రత్న కంకణ శోభిత మణిముక్తా సరాపార లసత్పలక సంతతి రత్నాంగుళి ప్రవితత ప్రభాజాలల సత్కర కంచుకీ గుంపితాపార నానా రత్నతతి ద్యుతి మల్లికా మోదితమ్మిల్ల మల్లికాళి సరావృత సువృత్త నిబిడోత్తుంగ కుచభారాల సాశివ మరపాశాం కుశాభీతి లసద్బాహు చతుష్టయ సర్వశృంగార వేషాఢ్య సుకుమారాంగవల్లరీ సౌందర్యధారా సర్వస్వ నిర్వ్యాజ కరుణామయీ నిజ సంలాప మాధుర్య వినిర్భర్సిత కశ్చపి కోటి కోటిరవిందూనాం కాంతిం యా బిభ్రతి పరా నానా సఖీభిః దాసీభిః తదా దేవాంగనాదిభిః సర్వాభిః దేవతాభిస్తు సమంతాత్ పరివేష్టిత ఇచ్ఛాశక్త్యా జ్ఞానశక్త్యా క్రియాశక్త్యా సమన్విత లజ్జా తుష్టిః తదా పుష్టిః కీర్తిః కాంతిః క్షమాదయా బుద్ధిర్మేధా స్మృతిర్లక్ష్మీర్మూర్తిమత్యోంగనా స్మృతాః జయా చ విజయా చైవాప్యజితా చాపరాజితా నిత్యా విలాసినీ దోర్ఘ్రీత్వఘోరా మంగళానవ పీఠశక్తయ ఏతాస్తు సేవంతే యాం పరాంబికాం యస్యాస్తు పార్శ్వభాగేస్తు నిధీతౌ శంఖపద్మకౌ నవరత్నవః నద్యః తథా వై కాంచనస్రవాః సప్తధాతువః నద్యో నిధిభ్యాంతు వినిర్గతాః సుధా సింధుందగామిన్యస్తాః సర్వాన్ నృపసత్తమా సా దేవీ భువనేశాని త్వద్వామాంకే విరాజతే సర్వే సత్వం మహేశస్య యత్సంఘాదేవ నాన్యథా చింతామణి గృహస్యాస్య ప్రమాణం శృణు భూమిప సహస్రయోజనాయాం మహాంతస్తత్ర చక్షతే తదుత్తరే మహాశాలాత్ పూర్వస్మాత్ ద్విగుణా స్మృతాః అంతరిక్షగతం త్వేతం నిరాధారం విరాజతే సంకోచశ్చ వికాసశ్చ జాయతేస్య నిరంతరం పటవత్కార్యవశతః ప్రళయే సజ్జనే తథా శాలానాం చైవ సర్వేషాం సర్వకాంతి పరావధి చింతామణి గృహం ప్రోక్తం యత్ర దేవీ మహోమయీ ఏ ఏ ఉపాసకాః సంతి ప్రతి బ్రహ్మాండవర్తినః దేవేషు నాగలోకేషు మనుష్వేష్వితరేషు చ శ్రీదేవ్యాస్తే చ సర్వేపి వ్రజంత్యత్రైవ భూమిప దేవీ క్షేత్రే ఏ త్యజంతి ప్రాణాన్ దేవ్యర్చనే రతాః ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वास्तदा मृतवः पराः द्राक्षारसवः काश्चिज्जम्बूरसवः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा वाप्यः कूपास्तदैव च यथेष्टपानफलता नन्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः सस्त्रीकाः सहस्रादिच्च वर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्ना केचित् सामीप्यतां गताः स्वरूपतां गता केचित् साश्रितां च परे गताः या यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटि महामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला साम्यावस्थात्मिकां शिवाम् कारण ब्रह्म रूपान्तां माया शबल विग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरम् न सूर्यचन्द्रौ नो विद्युत् कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यं सा कोट्यं सेनापीठे समाः
क्वचिद् विद्रुमशङ्काशम् क्वचिन्मरकतच्छवी विद्युद्भानुसमश्चायम् मध्य सूर्यसमम् क्वचित् विद्युत्कोटिमहाधारा सारकान्तितटम् क्वचित् क्वचित् सिन्दूर नीलेन्द्र माणिक्य सदृशच्छवी हीरसार महागर्भ दगद्दगितदिक्तटम् कान्त्या दावानलसमम् तप्त काञ्चन सन्निभम् क्वचित् चन्द्रोपलोद्गारम् सूर्योद्गारम् च कुत्रचित् रत्नशृङ्गि समायुक्तम् रत्नप्राकार गोपुरम् रत्नपत्रैर्रत्नफलैर्वृक्षैश्च परिमण्डितम् नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलम् कोकिलाकाकलीलापैः शुकलापैश्च शोभितम् सुरम्यरमणीयाम्बुलक्षावधि सरोवृतम् तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितम् शतयोजनम् मन्दमारुतसम्भिन्ना चलद्रुमसमाकुलम् चिन्तामणिसमूहानाम् ज्योतिषावितताम्बरम् रत्नप्रभाविरवितौ दगद्दगितदिक्तटम् वृक्षव्रातमहागन्धव्रातव्रातसुपूरितम् धूपधूपायितम् राजन् मणिदीपायुतोज्ज्वलम् मणिजालक सच्चिद्र तरलोधर कान्तिभिः निर्मोहजनकम् चैतद्दर्पणोदर संयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञातायाः सर्वायास्तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपति राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे ते त्वैवान्तर्भवन्ति इति ते वर्णितम् राजन् मणिद्वीपम् महत्तरम् महादेव्या परम् स्थानम् सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वम् पापम् विनश्यति प्राणोत्क्रमण सन्धौ तु स्मृत्वा तत्रैव गच्छति अध्याय पञ्चकम् त्वेतत्पटे नित्यम् समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्न हि नवीन गृह निर्माणे वास्तु यागे तदैव च पठितव्यम् प्रयत्नेन कल्याणम् तेन जायते।